वर्धयन्महे। अहमृते अमृतं ब्रह्मणे इन्द्रो मे बले स्थिता बलो हृदये हृदयन्महे। अहमृते अमृतं ब्रह्मणे अर्चन्यो मे मूर्ध्नि मूर्धा हृदये हृदयं मयि। अहमृते अमृतं ब्रह्मणि ईशासो मे मन्युश्रितः मन्युर्हृदये हृदयं मयि। अहम् अमृते अमृतं ब्रह्मणि आत्मा मात्मनि स्थितः आत्मा हृदये हृदयं मयि। अहम् अमृते अमृतं ब्रह्मणि पुनर्मात्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात्। वैश्वानरोऽन्ततिष्ठत्वमृतस्य गोपा गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्र नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवधूतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या चैषु शिवतमा शिवं बभूव ते धनुः। महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय चिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय श्री शिवाय श्रीमन्महादेवाय नमः। पतेरां पतये नमो नमो व्याधिनिन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो एतै जगतं पतये नमो नमो तारिणे क्षेत्राणां पतये नमो नमः श्रोताय हन्त्याय वनानां पतये नमो नमो मोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्ष्याणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः शमानाय निव्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निसङ्गिणे सेनानां पतये नमो नमः सुसङ्गिण सुधिमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमः शिखाविभ्यो जिगागुं सद्योमस्नतां पतये नमो नमः। नमो नमः शिणे गिरिचराय कुलञ्चानां पतये नमो नमः सुमद्यो धन्वादिभ्यश्च वो नमो नमो आयन् पानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्यो यो विसृजद्भ्यश्च वो नमो नमः सद्यो विद्यभ्यश्च वो नमो नमः आशिनेभ्यः सयानेभ्यश्च वो नमो नमः स्वपद्भ्यो यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो नामद्भ्यश्च वो नमो नमः स्वभाभ्यः समापदेभ्यश्च वो नमो नमः अश्वेभ्यो सपदिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविदन्ति यस्य वो नमो नमः पुनराभ्यसृगुंहदेव्यस्य वो नमो नमः गृत्सेभ्यो गृत्सपदिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो आयुभ्योऽकेभ्यश्च वो नमो नमो रतेभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्य नालिभ्यश्च वो नमो नमो शत्रुभ्य सङ्ग्रहेतृभ्यश्च वो नमो नमः भ्यो रथकार्यभ्यश्च वो नमो नमः कुलालेभ्य कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः विषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयोभ्यः सनीभ्यः यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च वित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुश्रवाय च सुमते च नमो अश्वाय च वामनाय च नमो बृहते च वत्सीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमो वासवे च जिराय च नमः शीघ्र्याय च शिव्याय च नमः ओम्याय च वशुन्याय च नमः स्रोतस्याय च द्वैताय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वदाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जगन्नाय च बुद्ध्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो वर्याय च खल्लाय च नमः श्रोत्राय च वशानाय च नमो वन्नाय च कक्ष्याय च नमो श्रवाय च प्रतिश्रवाय च नमः आसुसेनाय चासुरथाय च नमः शोराय च भविन्दते च नमो बर्विणे च मरुतिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुर्गाय च अनन्याय च नमो दृष्णवे च प्रमृषाय च नमो भूताय च प्रहिताय च नमो निसङ्गिणे च श्रुतिमते च नमः तीक्ष्णे सवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः शोध्याय च सरस्याय च नमः नाद्याय च वैशन्ताय च नमः कोप्याय च वट्टाय च नमो वत्स्याय च वत्स्याय च नमो मेघ्याय च विद्युत्ताय च नमः इन्द्रियाय च तप्याय च नमो वात्याय च रश्म्याय च नमो वासव्याय च वास्तुपाय च। कर्णाय च नमः मयोऽवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोतरणाय च नमः आकार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः श्रीकत्याय च प्रभायाय च नमः हिरण्याय च प्रपत्याय च नमः निगुंशिलाय च क्षयणाय च नमः कपर्दिने च कपर्दे च नमो पुष्टाय च गेहाय च नमः स्तल्प्याय च गेहाय च नमः काट्याय च गौवरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसभ्याय च रजस्याय च नमः। शुष्याय च नित्याय च नमो लोक्याय चोलप्याय च नमो पूर्व्याय च सूर्म्याय च नमो अन्याय च पर्णसद्याय च नमो पदुरमाणाय च विद्यते च नमो आखिदते च प्रखिदते च नमो भक्किरिकेभ्यो देवानागुं हृदेभ्यो नमो विच्छिणकेभ्यो नमो विचिन्तेभ्यो नमो आनिर्हतेभ्यो नमो आमे भक्तेभ्यः द्रापे अन्धसस्पते दरिद्रं नीललोहिताम् एषां पुरुषाणामेषां पशूनां माविर्मारो मुहे सं किं च नाममत या ते रुद्र शिवा तनो शिवा विश्ववे सजि शिवा रुद्रस्य मे सजि तया नु मृडजीवसे इमागुं रुद्राय तवशेकवर्धिने यद्विराय प्रभरामहे मतिम् समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति कयद्विराय नमसा विधेमते यच्छं चयोश्च मनुरायुजे विराजतस्यामदवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानो क्षितमुतमानो क्षितम् मानो बलिपितरं मोतमातरं प्रियामानस्तनुभूरुद्ररीरिष मानस्तोकेतन एमान अयोषिमानो गोषुमानो अस्ये सुरीरिष विरान्मानो रुद्रवामितो बलिर्हविसन्तो नमसा विधेमते आराते गुह्नौतपुरुषग्ने खेदिराय शुम्नमस्मते अस्तु रक्षा च नो अधि च देव व्रीहता च नः सर्वयच्छद्विवर्हा स्वीसुतं गर्भसदं यवानं मृगन्न भीममुप मुगम् मृडाचरित्रे रुद्धस्तवानु अन्यन्ते अस्मन्विपन्तु सेना परिणुरुद्धस्य हेतिर्गुणक्तोपरि ते सस्यधर्मधीरगायो अवस्ति रामगवद्वस्तनुः समीनिवस्तोकायतनयाय मृडय मीडुष्टमसिमतम शिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृतिं वसान आचर पिनाकं विप्रदागै विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयो नमस्मन्निवन्तु ताः सहस्राणि सहस्रशो तासामिष्यानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रसो ये रुद्राधिभूम्याम् ते सागुं सहस्रयोजने वदन्वानि तन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवादि नीलग्रीवासिति कण्ठा सर्वा अगत्यमाचरा नीलग्रीवासिति कण्ठादिवगुं रुद्रोपसृता ये वृक्षेषु सुन्दरा नीलग्रीवा विलोहिता ये भूतानामधिपतयो विशेखा सक्तवर्धिनाम् यन्नेषु विद्धन्ति पात्रे सुपिबतो जनाः ये पदं पतिरक्षयैलकृदाय ये तीर्थानि प्रचरन्ति श्रुकावन्तो सङ्गिनः ये एतावन्तस्य भूयगुं सश्रुतिषु रुद्रापितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि ये शामनं पात वर्षमिसवस्तेभ्यो दश प्राचेदश दश प्रतीचेदशोदीचेदशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं दुष्मुयस्य नो द्यश्चितं भोजं मे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात्। श्रेयो रुद्रो विश्वाभुवनाभिवेश तस्मै रुद्राय नमोऽस्तु। ये ते सहस्रमयुतं पासा मृत्यो मत्तायहं तवे तान् यज्ञस्य मायया सर्वानवयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। प्राणानं ग्रन्थिरुचिरुद्रुमाविशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। नमोऽस्तु यस्विसुसुधन्वायु विश्वस्य खयति भेषजस्य यत्स्वामहेशौ। मनसाय रुद्रं नमो। बिर्देवमसुरं दुवश्य अयं मे भगवानयं मे भगवत्तरः अयं मे विश्वमे सजोयगुं शिवा विमर्शना। ॐ शान्ति शान्ति शान्ति। एतं पुरुषं महन्तम् आदित्यवर्णतमसस्तु पारे सर्वाणि रूपाणि विचित्य धीराम् नामानि कृत्वा विबध्नन् यदास्ते धाता पुरस्ताद्य मुदा जहार शक्रप्रविद्वन् प्रदिशस्तस्राम् तमेव विद्वानमृतम् इह भवति नानपन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् तेहानाकम् महिमान संशते यत्र पूर्वेशाद्य सन्ति देवाम् अद्य सम्भुतम् पृथिव्यैरशाच विश्वकर्मण समवर्ततादीम् तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसः तमेव विद्वानमृतम् इह भवति नान्यपन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनं पदमिच्छन्ति वेधसः। यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो रुचाय ब्रह्मणे रुजं ब्रह्म जनयन्तः देवा अग्रे तदब्रुवन् यस्नैवं ब्राह्मणो विद्यते तस्य देवा शन्वसे। त्रिसत्यलक्ष्मस्य पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यातम् विश्वं मनेषाण अमुं मनेषाण सर्वं मनेषाण तच्छयोरावृणीमहे धातुं यज्ञाय धातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्ते मानस्येभ्याम् ऊर्ध्वं जिगातु मे सदम् नो अस्तु द्विपदे सं चतुष्पदे। आत्मलिङ्गं भजरे अति अद्भुतलिङ्गं भजरे। आत्मलिङ्गं भजरे अद्भुतलिङ्गं भजरे। आत्मलिङ्गं आत्मलिंगं भजरे अति अद्भुतलिंगं भजरे।